Broadcast is now starting. All attendees are in listen-only mode. नमस्कारः। शुद्धिकौमुदी कक्षां प्रति भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतनकक्षायां रूपलिङ्गवचनादिदोषाः इति विषये कांश्चन अंशान् दृष्टवन्तः। तस्य अनुवर्तनम् इदानीं कुर्मः। लिङ्गविषये ये अंशाः पूर्वम् उक्ताः तेषु शेषः इति विषये वयं पश्यन्तः आस्म। 20 उदाहरणानि अस्माभिः दृष्टानि। ततः अग्रे अधुना पश्यामः। हिमालये सर्वत्र हिमः एव परिदृश्यते इति वयं बहुधा प्रयोगं कुर्मः। हिमशब्दः नपुंसके, अतः हिमम् इति प्रयोक्तव्यम्। तुषारः तुहिनं हिमम् इति अमरकोशः। मम कार्ये बहूनि विघ्नानि आगतानि इति दोषपूर्णं वाक्यं प्रयुज्यते। बहवः विघ्नाः आगताः इति प्रयोक्तव्यम्, यतः विघ्नशब्दः पुल्लिङ्गे अस्ति। विघ्नोऽन्तरायः प्रत्यूहः इति अमरकोशः। पूर्णा कुक्षिः, अत्र कश्चन दोषः अस्ति। पूर्णा इति भवेत्, विसर्गः नास्ति अत्र अस्मिन् स्थले। पूर्णा कुक्षिः यस्य सः पूर्णकुक्षिः इति दोषयुक्तं वाक्यं पूर्णः कुक्षिः इति प्रयोक्तव्यं, यतः कुक्षिशब्दः पुल्लिङ्गे अस्ति। अमरकोशे अस्य पर्यायपदानि दर्शितानि। पिचण्डपक्षे जठरोदरं तुन्दम् इति अमरकोशः। धनिकेन कम्बलानि वितीर्णानि। कम्बलशब्दः पुल्लिङ्गे अस्ति। कम्बलाः वितीर्णाः इति प्रयोक्तव्यम्। कम्बलानि इति अशुद्धम्। समौ रल्लककम्बलौ इति अमरकोशः। अरण्ये कुटीराणि सन्ति इति अस्माभिः बहुधा दोषपूर्णं प्रयुज्यते। कुटीराः इति प्रयोक्तव्यम्। कुटीरशब्दः पुल्लिङ्गे अस्ति। रस्वाकुटी, तस्य र इति प्रत्ययः कुटीरः इति शब्दः सिद्ध्यति। एषः पुल्लिङ्गे रूढः अस्ति। तत्र किञ्चन सूत्रं दर्शितं सिद्धान्तकौमुद्यां। कुटीशमीशुण्डाभ्यां रः इति, तस्य पुल्लिङ्गं कुटीरशब्दः पुल्लिङ्गे एव इति तत्र निरूपितम्। तथैव अग्रिमं वाक्यं वसन्तऋतुः उपस्थिता। उपस्थितः इति प्रयोक्तव्यं, यतः ऋतुशब्दः पुंसि न तु स्त्रियाम्। अमरकोशे प्रयोगः अस्ति षडमी ऋतवः पुंसि। मेदिनीकोशे ऋतुर्वर्षादिषट्सु च आर्तवे मासि च पुमान् इति प्रयोगः अस्ति। अतः ऋतुशब्दः पुल्लिङ्गे एव न तु स्त्रीलिङ्गे। तस्य ललाटः विशालः अस्ति इति बहुधा प्रयुज्यते। ललाटं विशालम् इति प्रयोक्तव्यं, यतः ललाटशब्दः नपुंसकलिङ्गे अस्ति। भाले गोध्यलिका अलीकललाटानि इति हैमनाममालायां प्रयोगः अस्ति। अतः ललाटशब्दः नपुंसके एव। ललाटं विशालम् इत्येव। तस्मिन् राज्ये सुभिक्षा अवर्तत। सुभिक्षम् इति प्रयोक्तव्यं। सुभिक्षं नाम धान्यसमृद्धिः। तस्मिन् अर्थे नपुंसकता एव। सुभिक्षाणि विचित्राणि इति पञ्चतन्त्रे प्रयोगः।
सिद्धान्तकौमुद्यां प्रसिद्धः प्रयोगः सुवृष्टिश्चेत् अभविष्यत् तदा सुभिक्षम् अभविष्यत् इति प्रयोगः सिद्धान्तकौमुद्यां दर्शितः। एतावत्पर्यन्तं लिङ्गविषये 28 वाक्यानि अस्माभिः दृष्टानि शेषः इत्यस्मिन् विषये। अग्रे उत्तरपदस्य विषये वयं पश्यामः। ततः पूर्वम् एतावता उक्तेषु विषयेषु केऽपि सन्देहाः सन्ति चेत् प्रष्टुम् अर्हन्ति। कुमारशंकर महोदय। समौ रल्लत कम्बलौ अस्य वाक्यस्य अर्थः किम्? तस्य कम्बलशब्दः पुल्लिङ्गे अस्ति इति द्योतयितुम् अमरकोशे दर्शितम् अस्ति, अमरकोशवाक्यं दर्शितम् अस्ति। रल्लक इति शब्दः अपि पुल्लिङ्गे, कम्बलशब्दः अपि पुल्लिङ्गे इति अर्थः। समौ समानौ इत्यर्थः। what does that mean? समानौ इति okay उभौ अपि पुल्लिङ्गे एव इति। okay thank you. शारदा महोदय। okay शारदा महोदय यदि सन्देहः अस्ति चेत् पृच्छतु। भवत्याः ध्वनिः अत्र न श्रूयते। अधुना इदानीं श्रूयते। श्रूयते। नमस्ते। नमस्ते। ललाटः इति गतवर्गे केचन शब्दाः उभयलिङ्गाः इति उक्तवान् किल? सत्यं। तद् रीत्या ललाटः पुल्लिङ्गं भवति वा? पूर्वतनकक्षायां तथा ललाटशब्दः उक्तः आसीत् वा? न ललाटशब्दः न, अन्ये शब्दाः ललाटशब्दः नपुंसकलिङ्गे एव। धन्यवादः। तृप्ति महोदयायाः कोऽपि सन्देहः अस्ति वा? हस्तम् उत्तोलितवती अस्ति बहुकालतः। कुमारशंकर महोदय। it's okay thank you. अग्रिमं विषयं पश्यामः। उत्तरपदम् इति अग्रिमः विषयः। कानिचन पदानि उत्तरपदत्वेन प्रयुज्यन्ते। तेषां लिङ्गविषये प्रमादः कृतः दृश्यते कदाचित्। तादृशानि पदानि अत्र सङ्गृहीतानि सन्ति। मात्रम् इति कश्चन शब्दः। महाराजस्य एकमात्रः पुत्रः वीरवर्मा। एकमात्रं पुत्रः इति
प्रयोक्तव्यम् यतः मात्रशब्दः नपुंसके अस्ति स च नियतलिङ्गः अतः नपुंसके एव तस्य प्रयोगः अमरकोशे उक्तमस्ति मात्रं कार्त्स्ने अवधारणे इति मात्रम् इत्येव नपुंसकलिङ्गे उक्तमस्ति अतः एकमात्रं पुत्रः इत्येव प्रयोक्तव्यम् मात्रशब्दः अन्येषु अपि अर्थेषु प्रयुज्यते अवधारणम् एव इत्यर्थे एकः एव एकमात्रं क्षणः एव क्षणमात्रम् अथैव साकल्यार्थे साकल्यं नाम सर्वम् इत्यर्थः प्राणिमात्रं न हिंसति नाम कमपि प्राणिं न हिंसति इति अर्थः मात्रम् इति प्राणिमात्रम् इति मानार्थे मापनम् इत्यर्थे मात्रशब्दः प्रयुज्यते रेखामात्रं कोशमात्रम् इति अत्र मात्रप्रत्ययः अतः मात्रशब्दः नपुंसके एव अस्ति अतः एकमात्रम् इत्येव प्रयोक्तव्यम् आस्पदशब्दः अस्ति प्रसिद्धः एषः सन्तोषास्पदः विषयः इति बहुधा अस्माभिः प्रयुज्यते सन्तोषास्पदम् इति प्रयोक्तव्यं विषयोऽयं सन्तोषास्पदं यतः आस्पदशब्दः नपुंसकलिङ्गे अस्ति स च नियतलिङ्गकः अतः विशेष्यं यदस्ति विषयशब्दः विशेष्यः अत्र विशेषणभूतः आस्पदशब्दः नपुंसके एव विषयशब्दः पुल्लिङ्गे अस्ति इति कारणेन आस्पदशब्दे लिङ्गभेदः न भवति सन्तोषास्पदं विषयः इत्येव प्रयोक्तव्यम् प्रायशब्दः अत्यन्तं प्रसिद्धः प्रायः पाठः समाप्तप्रायः इत्यत्र प्रायशब्दः अस्ति उत्तरपदत्वेन प्रयुज्यमानः प्रायशब्दः विशेष्यनिघ्नः अतः सः विशेष्यस्य लिङ्गानुगुणं रूपभेदं प्राप्नोति पुल्लिङ्गे उदाहरणं पाठः समाप्तप्रायः पाठः इत्यस्ति अतः समाप्तप्रायः स्त्रीलिङ्गे चेत् रात्रिः गतप्राया नपुंसकलिङ्गे समाप्तप्रायं कार्यम् प्रायशब्दस्य द्वौ अर्थौ स्तः प्रायो बाहुल्यतुल्ययोः इति कोशः बाहुल्यं नाम अधिकम् इत्यर्थः तुल्यं नाम समानम् इति अर्थः अतः प्रायशब्दस्य विषये सः विशेष्यनिघ्नः इति कारणतः उत्तरपदे यत् लिङ्गं विशेष्यस्य यद् लिङ्गं भवति तदनुगुणं रूपभेदं प्राप्नोति बहूनि विशेषणानि संस्कृतभाषायां प्रयुज्यन्ते तेषां शब्दानां मूलः अर्थः अन्यः भवति किन्तु प्रशंसानिमित्तं वा अथवा अन्यस्य अर्थस्य द्योतनाय व्याघ्र पुङ्गव अत्र कश्चन दोषः अस्ति पुङ्गव इति भवितव्यं व्याघ्र पुङ्गव ऋषभ कुञ्जर सिंह शार्दूल नागादयः उत्तरपदत्वेन प्रयुज्यमानाः श्रेष्ठ अर्थतां व्यञ्जयन्ति तदवसरे ते स्वार्थं जहति एतानि सर्वाणि पदानि पुल्लिङ्गे भवन्ति उदाहरणानि पुरुषव्याघ्रः कविपुङ्गवः अत्रापि कश्चन अक्षरदोषः अस्ति कविपुङ्गवः इति पण्डितर्षभः कविकुञ्जरः पुरुषसिंहः नरशार्दूलः इति एते श्रेष्ठमर्थं वदन्ति इति विषये किं प्रमाणम् इत्युक्ते अमरकोशः प्रमाणम् स्युत्तरपदे व्याघ्रपुङ्गवर्षभकुञ्जराः सिंहशार्दूलनागाद्या पुंसि श्रेष्ठार्थगोचराः इति एते शब्दाः पुल्लिङ्गे श्रेष्ठम् अर्थं गमयन्ति इति अमरकोशः वदति अतः अत्र एतेषु सर्वेषु शब्देषु
व्याघ्रः इत्यस्य ऋषभः इत्यस्य सिंहः इत्यस्य पशुविशेषः इति अर्थः न, किन्तु श्रेष्ठः इति अर्थः। पुरुषव्याघ्र इत्युक्ते श्रेष्ठः पुरुषः इति। कविपुङ्गवः इत्यस्य श्रेष्ठः कविः इति अर्थः। कविकुञ्जरः इत्यस्य श्रेष्ठः कविः इत्यर्थः। नरशार्दूलः इत्यस्य श्रेष्ठः नरः इत्यर्थः। पुरुषसिंहः पण्डितर्षभः इत्यत्रापि तथैव। एते शब्दाः श्रेष्ठ इति अर्थं गमयन्ति। अन्ये केचन शब्दाः सन्ति संस्कृतभाषायां। ते प्रशस्तः इति अर्थं गमयन्ति। मतल्लिका, मचर्चिका इत्यादयः केचन शब्दाः विशिष्टाः शब्दाः सन्ति। ते शब्दाः प्रशस्तवाचकाः, समीचीनम् इति अर्थं द्योतयन्ति। प्रशस्तः पुरुषः, पुरुषमतल्लिका। प्रशस्तः ब्राह्मणः, ब्राह्मणमचर्चिका। प्रशस्तः मनुष्यः, मनुष्योद्धः। प्रशस्ता कुमारी, कुमारी तल्लजः। प्रशस्तः पण्डितः, पण्डितप्रकाण्डम् इति। एते शब्दाः ये उक्ताः मतल्लिका, मचर्चिका, उद्धः, तल्लजः, प्रकाण्डम् इति एते शब्दाः नियतलिङ्गाः। अतः पुरुषमतल्लिका इति पदं स्त्रीलिङ्गे अस्ति चेदपि प्रशस्तं पुरुषम् एव द्योतयति। प्रकाण्ड इति अन्यः शब्दः यः उक्तः सः नपुंसकलिङ्गे अस्ति। एतस्य विषयेपि अमरकोशः एव प्रमाणम्। मतल्लिका, मचर्चिका, प्रकाण्डमुद्धतल्लजौ प्रशस्तवाचकानि अमूनि इति। एते शब्दाः प्रशस्तवाचकाः इति अमरकोशः वदति। अत्र समासः कथम् इति प्रश्ने सति ते शब्दाः रूढिशब्दाः इत्यतः प्रशंसावचनैश्च इति सूत्रेण समासः भवति इति समासविषये कश्चन विचारः। अत्र विषयः नाम एते शब्दाः प्रशस्तवाचकाः, ते सर्वेपि नियतलिङ्गाः। अतः पुरुषमतल्लिका, ब्राह्मणमचर्चिका इति स्त्रीलिङ्गे अस्ति चेदपि ते पुरुषम् एव द्योतयन्ति इति विशेषः एतेषां शब्दानां। पुरुषाणां पुङ्गवः अयं सर्वजनप्रियः। अत्र पुरुषाणां पुङ्गवः इति न प्रयोक्तव्यं, किन्तु पुरुषपुङ्गवः इति समस्तं रूपम् एव प्रयोक्तव्यं। पुरुषशब्दः यदा उत्तरपदं भवति तदा एव श्रेष्ठार्थवाचकः भवति। समासे अकृते तस्य तादृशं सामर्थ्यं नास्ति। अतः पुरुषपुङ्गवः इति समस्तं रूपम् एव प्रयोक्तव्यं। पुरुषाणां पुङ्गवः इति व्यस्तप्रयोगः न समीचीनः। ये अस्माकं गुरवः भवन्ति, यदा तेषां विषये गौरवसहितं वाक्यव्यवहारं कुर्मः तदा अस्माभिः चरणपाद इत्यादीनां पदानां प्रयोगः क्रियते। तेन आचार्यचरणात् विद्या अधिगृहीता। आचार्यपादः शिष्यम् आशीर्वादेन अनुगृहीतवान्। अत्र सर्वत्रापि अस्माभिः बहुवचनान्तम् एव रूपं प्रयोक्तव्यम्। आचार्यचरणेभ्यः, आचार्यपादाः इति बहुवचनान्तं रूपं वक्तव्यम्। चरणपाद इत्यादयः शब्दाः तत्पुरुषसमासे उत्तरपदत्वेन प्रयुज्यमानाः बहुवचनान्ताः एव पूजार्हतां द्योतयन्ति, न तु एकवचनान्ताः। वाग्व्यवहारादर्शः इति यत् प्रसिद्धं पुस्तकमस्ति चारुदेवशास्त्रिभिः रचितं, तत्र तैः उच्यते तत्पुरुषे समासे उत्तरपदं चरणशब्दः बहुत्वे वर्तमानः पूजावचनः भवति, न तु एकत्वे इति। अतः आचार्यचरणेभ्यः, आचार्यपादाः इत्यादि अस्माभिः बहुवचनान्तं रूपम् एव प्रयोक्तव्यम्।
वरशब्दः संस्कृतभाषायाम् अत्यन्तं प्रसिद्धः। वरशब्दस्य बहवः अर्थाः सन्ति। तपोभिरिष्यते यस्तु देवेभ्यः सवरो मतः इति एकः वरशब्दः। जामात्रर्थकः विवाहादिषु प्रयुज्यमानः अपरः वरशब्दः। श्रेष्ठः इत्यर्थकः वरशब्दः। मनाक् प्रियम् इति अर्थकः वरशब्दः। प्रथमे द्वितीये च अर्थे वरशब्दः पुल्लिङ्गे, तृतीये अर्थे सः विशेष्यनिघ्नः। तस्य अर्थः त्रिषु अपि लिङ्गेषु वर्तमानः। चतुर्थे अर्थे सः नपुंसकलिङ्गः, तत्पदं नपुंसकलिङ्गम् अव्ययं च। मनाक् इति विषये इति अर्थे मनागिष्टे वरं क्लीबं केचिदाहुस्तदव्ययम् इति। किरातार्जुनीयेऽपि प्रयोगः परं विरोधोऽपि समं महात्मभिः इति। अस्य लौकिकप्रयोगः तस्य सहवासतोऽपि दूरे एव स्थितिः वरम् इति। मनाक्प्रियार्थे वरशब्दः एकवचनान्तः अपि। यथा पूर्वमुक्तं मनाक् प्रियम् इति अर्थे सः एकवचनान्तः अव्ययम् इति। वरं हि भुक्तानि तृणान्यरण्ये इति बुद्धचरिते प्रयोगः अस्ति। तथैव प्रसिद्धः सरोवरशब्दः। सरशब्दः नपुंसके इति सर्वेपि जानन्ति। सरोवरशब्दः किं लिङ्गकः इति पृष्टे नपुंसकलिङ्गकः इति वदेयुः, किन्तु सरोवरशब्दः पुल्लिङ्गे अस्ति। प्रसिद्धाः वैयाकरणाः चारुदेवशास्त्रिणः वदन्ति पुंसि एव अयं सरोवरशब्दः प्रयुज्यते लोकाश्रयत्वात् लिङ्गस्य इति। अतः सरोवरं मया दृष्टं, सरोवरं सुन्दरम् इति प्रयोगाः असाधवः भवन्ति। सरोवरः इति पुल्लिङ्गे एव प्रयोक्तव्यम्। एतावत्पर्यन्तं ये विषयाः उक्ताः तेषु केऽपि सन्देहाः सन्ति चेत् प्रष्टुम् अर्हन्ति। कृपया हस्तम् उत्तोलयन्तु। महादेवन महोदय, कृपया प्रश्नं पृच्छतु। नमस्ते। नमस्ते। पादशब्दं बहुवचने एव प्रयोक्तव्यम् इति भवता उक्तं। कः शब्दः? पादशब्दः। पादशब्दः न सः। इदानीं यः केवलं पादशब्दः इति न, अत्र आचार्यः इति यदा वक्तव्यं भवति अस्माभिः तत्र बहुवचनान्तं रूपम् इति। गुरुः इत्यर्थे गुरोः कृते यदुच्यते आचार्य इति, आचार्यपादः इति, तत्र आचार्यपाद इति यदा प्रयुज्यते तदा एकवचनं न बहुवचनमेव इति। तत्र पाद इत्यस्य श्रेष्ठः गुरुः इति अर्थः, आचार्यपादाः इति। यथा स्वामिनां कृते श्रुतिस्मृतिपुराणानां अवगतं। यथा श्रुतिस्मृतिपुराणानाम् आलयम् अवगतं। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादम् इति उच्यते। सत्यम्।
नमामि भगवत्पादं शङ्करं लोकशङ्करम् सत्यम् इति अस्ति तत्र तत्र श्लोके। सः श्लोकः पूर्वारभ्य तथा रूढः अस्ति अतः यत्र इदानीं लोके भगवत्पादम् इति न श्रूयते। अत्र यद् वाग्व्यवहारादर्श इति ग्रन्थे चारुदेवशास्त्रिभिः एवमुक्तं तत्र बहुवचने प्रयोगः एव समीचीनः इति एकवचनेन इदानीं श्रूयते इदानीं श्रूयते इदानीं श्रूयते हरि ओम् हरि ओम् हरि ओम् श्रूयते। हरि ओम् इदानीं श्रूयते। तत्र एतेषाम् अभिप्रायः अस्ति चारुदेवशास्त्रिमहोदयानां बहुवचनान्ते यदा प्रयोगः भवति सः एव समीचीनः प्रयोगः प्रशस्तः प्रयोगः इति एकवचने न प्रयोक्तव्यमेव इति नास्ति यथा सः प्राचीनश्लोकः एव अस्माकं प्रमाणं भगवत्पादमिति किन्तु प्रशस्तः प्रयोगः बहुवचनान्तप्रयोगः एव एकवचनान्तः न इति तेषाम् अभिप्रायः कुत्रचित् एकम् उदाहरणं स्यात् एकवचनस्य किन्तु प्रशस्तः समीचीनः प्रयोगः बहुवचनप्रयोगः एव इति तेषाम् अभिप्रायः धन्यवादः। वृन्दा महोदय परं विषयस्य विवरणं पुनः कर्तुं शक्यते कस्य विषयस्य परं परं वरं वरं वरम् इति वरशब्दः व्यवहारे बहुधा प्रयुज्यते तस्य अनेके अर्थाः सन्ति यः प्रथमः द्वितीयः अर्थः अस्ति तेषु अर्थेषु वरशब्दः पुल्लिङ्गे भवति तृतीये अर्थे सः विशेष्यनिघ्नः त्रिषु लिङ्गेषु अपि भवति चतुर्थे अर्थे सः नपुंसकलिङ्गः भवति इति वरशब्दस्य सामान्यतः विवरणं कृतम्
प्रथमे द्वितीये अर्थे पुल्लिङ्ग सत्यं पुल्लिङ्गः एव वरः इत्येव तस्य उदाहरणं तदेव उपरि प्रथमं तद् उदाहरणमेव देवेभ्यः सः वरो मतः इति तद् उदाहरणमेव अकल्पिता महोदय हरि ओम् हरि ओम् हा तद् चरणं तथा च पादं तद् स्लैड् दर्शयितुं शक्यते वा तस्मिन् प्रथमवाक्यद्वयं यदस्ति आचार्यचरणात् विद्या तथा च आचार्यपादः शिष्यम् आशीर्वादेन अनुगृहीतवान् अत्र उदाहरणार्थं यद् दत्तमस्ति तत्र एकवचने प्रयोगः अस्ति खलु एकवचने प्रयोगः सः असाधु इति वक्तुं असाधु इति वक्तुं न कर्तव्यः न करणीयः इति न करणीयः इति वक्तुं तदस्तु अस्तु दर्शयतु श्रीधर महोदय नमस्ते मान्ये वरस्य विषये अत्र मनाक् प्रियम् इति उदाहरणम् अस्ति सत्यं किञ्चित् मनाक् इत्यस्य किञ्चित् इत्यर्थः तस्मिन् अर्थे सः नपुंसकलिङ्गं भवति इति वरशब्दः नपुंसकलिङ्गे भवति मनाक् प्रियम् इत्युक्ते किञ्चित् इत्युक्ते तत्र इच्छा नास्ति इति अनिच्छा इति अर्थः तत्र दर्श्यते यथा तत्र बुद्धचरिते वरं हि भुक्तानि तृणान्यरण्ये इति उदाहरणम् अस्ति तृणानां वा भोजनं कुर्मः इति नाम अनिच्छा एव तत्र मनाक् प्रियं प्रियमेव इति नास्ति किञ्चित् प्रियम् अप्रियम् इति तथा अर्थः अस्ति तादृशे अर्थे सः नपुंसकलिङ्गं प्राप्नोति धन्यवादः कक्षायाः यदा विज्ञापिका दत्ता आसीत् तदा कश्चन विषयः उक्तः आसीत् मल्लिका गोपाल इत्यादि प्रयोगाः सन्ति तत्र कथं तेषां किं लिङ्गं प्रयोक्तव्यम् इति विषये कश्चन विषयः प्रस्तुतः आसीत् केचन शब्दाः विज्ञापिकायां दत्ताः आसन् तं विषयम् अत्र इदानीं पश्यामः आधुनिके काले महिलानां नामानि श्रूयन्ते मल्लिका गोपाल सरस्वती दिवाकर वन्दना नागराज इत्यादीनि अत्र मल्लिका सरस्वती वन्दना इत्यादीनि महिलानां नामानि आधुनिकव्यवहारानुसारं स्वनाम्ना पत्युः नाम योजयन्ति ततः मल्लिका गोपाल सरस्वती दिवाकर इत्यादि नामानि सिद्ध्यन्ति एतानि अखण्डपदानि प्रकृतिप्रत्ययरहितानि च इति कदाचित् चिन्तनं भवति अत्र मल्लिका शब्दः व्युत्पन्नः गोपालशब्दः अपि व्युत्पन्नः एव किन्तु मल्लिका गोपाल इति या आनुपूर्वी दृश्यते तया ताम् आनुपूर्वीं साधयितुं समासशास्त्रं नाम समासस्य सूत्रं किमपि नास्ति अतः तत्पदं प्रकृतिप्रत्ययरहितम् इति चिन्तनीयं स्यात् तथैव एकव्यक्तिबोधकम् इति वक्तुम् अखण्डं पदम् इति वक्तव्यं कदाचित् लेखनावसरे पदयोः मध्ये स्थलं दीयते इत्यनेन तत्पदं भिन्नम् इति भ्रमः न करणीयः सम्यक् दर्शनाय स्थलं मध्ये स्थलावकाशः दर्शितः भवति किन्तु तत् अखण्डं पदम् एव एवं मल्लिका गोपाल इति इत्यादि पदं सिद्धं प्रश्नः उदेति एतस्य पदस्य किं लिङ्गम् इति वाच्या व्यक्तिः तु स्त्री अतः स्त्रीत्वं मनसि निधाय मल्लिका गोपाला इति आकारान्तं वदामः चेत् अथवा
गोपालशब्दस्य पुल्लिङ्गं गोपालशब्दः पुल्लिङ्गः इति मनसि निधाय मल्लिका गोपालः इति वक्तव्यं वा इति पुल्लिङ्गे प्रयोगः क्रियते स्त्रियाः बोधः कथं भवेत् इति प्रश्नः। स्त्रीत्वे कृते अन्तिमपदगतं पुंस्त्वं बाधते। यदि मल्लिका गोपालः इति वदामः, गोपालः इति यः भवति तस्य पुल्लिङ्गम् इति कदाचित् अवगमनं न भवेत्। पुंस्त्वे कृते तद् वाच्यव्यक्तिगतं स्त्रीत्वं बाधते। एतादृशे स्थले का व्यवस्था इति प्रश्नः। पुल्लिङ्गं प्रयोक्तव्यं वा स्त्रीलिङ्गं वा इति। तत्र प्रसिद्धाः वैयाकरणाः रङ्गनाथशर्माणः उक्तवन्तः पुंस्त्वम् एव युक्तम् इति। यतः लिङ्गव्यवस्था शब्दस्य भवति न तु अर्थस्य। शब्देन वाच्यस्य अर्थस्य यत्किञ्चित् लिङ्गं स्यात् नाम। शब्दगतं तु लिङ्गं व्याकरणादिविधिम् अनुसरति। गोपालशब्दः पुंसि, अतः मल्लिकागोपालशब्दोऽपि पुंसि एव स्यात्। तद्वाच्या व्यक्तिः स्त्री चेदपि न कापि आपत्तिः। व्यक्तिः मित्रम् इति पदानि एव अत्र उदाहरणभूतानि। अतः मल्लिका गोपाल सरस्वती दिवाकर इत्यादीनां शब्दानां पुंस्त्वमेव युक्तं भवति। केचन तत्र स्त्रीलिङ्गम् अपि वदन्ति, किन्तु आधिक्येन पुल्लिङ्गमेव वरम् इति मुख्यः अभिप्रायः। वृन्दा महोदयायाः प्रश्नः अस्ति वा? नास्ति, किमपि नास्ति, धन्यवादः। श्रीधर महोदयस्य प्रश्नः अस्ति वा? नास्ति महोदय। तथैव स्वामिनः ये भवन्ति तेषां नामानि प्रायः तेषां नाम्नाम् अन्ते भारती इति वा अथवा सरस्वती इति वा अन्ते श्रूयते। लोके ये मठाधिपतयः भवन्ति तेषां नामानि चन्द्रशेखरभारती इति वा चन्द्रशेखरसरस्वती इति वा इत्येवं श्रूयन्ते। एतादृशानां भारती सरस्वती इत्यन्त आदीनां पदानां किं लिङ्गम् इति प्रश्नः। वाच्यस्य अर्थस्य पुंस्त्वं तु स्फुटमेव। ते सन्यासिनः पुरुषाः चेत् पुल्लिङ्गम् इति सर्वे जानन्ति। शब्दस्य अन्ते श्रूयमाणानां भारती सरस्वती इत्यादीनां पदानां स्त्रीत्वं लोके प्रसिद्धं। भारती इति स्त्रीलिङ्गं, सरस्वती इति स्त्रीलिङ्गम्। एवं स्थिते तेषां पदानां किं लिङ्गम् इति प्रश्नः। अत्र पूर्वोक्ता युक्तिः एव अत्रापि स्मरणीया। पदगतस्य लिङ्गस्य एव प्राधान्यं भवति। अतः भारती सरस्वती इत्यन्तानि पदानि ईकारान्तस्त्रीलिङ्गानि एव इति निर्णयः। अत्र स्मरणीयः अंशः, अत्र यदा लिङ्गविषयकचर्चा कृता तदा भारती इत्यादीनि पदानि स्वीकृतानि। प्रायः गृहीतसन्न्यासानां मठाधीशानां भवन्ति तानि पदानि। तेषां निर्देशावसरे बहुवचनप्रयोगः एव शिष्टसम्मतः। अतः यद्यपि तेषां नाम भारती इति भवति, तथापि चन्द्रशेखरभारती इति अस्ति चेदपि भारती स्वामिनः इति बहुवचनप्रयोगः एव युज्यते, न तु एकवचनप्रयोगः। शब्दप्रयोगस्य अवसरे शब्दगता लिङ्गव्यवस्था एव अनुसरणीया, न तु तद्वाच्यार्थगता लिङ्गव्यवस्था इति अस्य सारः। अग्रे अस्माभिः वचनम् इति विषयः स्वीक्रियते। अत्र कक्षायां बहुधा बेङ्गळूरुनगरे महती वृष्टिः अस्ति इति कारणतः मध्ये मध्ये विच्छेदः जातः। अतः एतां कक्षाम् अत्र समापयामः।
अन्तर्जालव्यवस्था मध्ये मध्ये छिन्ना भवन्ति अस्ति। अग्रिमकक्षायाम् अन्यान् विषयान् वयं स्वीकुर्मः। धन्यवादाः।